शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये शान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। पुरा शक्रमुपस्थाय तवोर्वीं प्रतियास्यतः। पुरा शक्रमुपस्थाय तवोर्वीं प्रतियास्यतः। पुरा शक्रमुपस्थाय तवोर्वीं प्रतियास्यतः। आसीत् कल्पतरुच्छायाम् आश्रिता सुरभिः पथि। आसीत् कल्पतरुच्छायामाश्रिता सुरभिः पथि। आसीत् कल्पतरुच्छायामाश्रिता सुरभिः पथि। पुरा शक्रम् उपस्थाय तव उर्वीं प्रति यास्यतः। आसीत् कल्पतरुः छायाम् कल्पतरुच्छायाम् आश्रिता सुरभिः पथि। उपस्थाय आसीत् का आसीत् कल्पतरु सुरभिः आसीत्। सुरभिः कथं भूता सुरभिः आश्रिता कामाश्रिता कल्पतरुच्छायाम् आश्रिता सुरभिः आसीत्। कुत्र आसीत् पथि कस्य पथि यास्यतः। तद् यास्यतः विशेषणं विशेष्यं किम् तव यास्यतः कां प्रति यास्यतः उर्वीं प्रति यास्यतः। किं कृत्वा उपस्थाय कम् उपस्थाय पुरा शक्रमुपस्थाय उर्वीं प्रति यास्यतः तव पथि कल्पतरुच्छायाम् आश्रिता सुरभिः आसीत्। सुन रही है? पुरा शक्रमुपस्थाय उर्वीं प्रति यास्यतः तव पथि कल्पतरुच्छायाम् आश्रिता सुरभिः आसीत्। पुरा पूर्वस्मिन् काले पुरा नाम पूर्वस्मिन् काले शक्रः नाम कः इन्द्रः इन्द्रम् उपस्थाय नाम संसेव्य नाम सेवयित्वा सेवां कृत्वा नाम इन्द्रस्य दर्शनं तेन सह वार्तालापं च कृत्वा उर्वीं प्रति उर्वी नाम भूमिः पृथिवीं प्रति यास्यतः नाम गच्छतः पृथिवीं प्रति गच्छतः तव दिलीपस्य पथि नाम मार्गे कल्पतरुच्छायां कल्पतरुः नाम ज्ञायते वा कल्पतरुः इति तत्र देवलोके विद्यमानः
एकः वृक्षविशेषः, देववृक्षविशेषः। तर्हि कल्पतरुच्छायां, तर्हि तादृशकल्पतरोः छायाम् आश्रिता, नाम तादृशछायायां स्थिता सुरभिः। सुरभिः नाम कामधेनुः। कामधेनुः, कामधेनुः नाम ज्ञायते खलु? इन्द्रस्य इदं भवति, यत्किञ्चित् अपेक्षितं चेत् सा एव ददाति इति कामधेनुः। सा कामधेनुः आसीत्। तर्हि भवान् यदा शक्रं संसेव्य पृथिवीं प्रति पुनः निर्गच्छन् आसीत्, तदा तव मार्गे कल्पतरोः समीपे इयं कामधेनुः आसीत्। पुरीर्दो, I think you are able to understand. So I am now trying to shift into Sanskritam totally, so that you will also be able to read it. Asit. Pura. So எனக்கு ஃபுல்லா சரியா புரியல ஜி. சரி, நான் சொன்னது உனக்கு என்ன புரிஞ்சதோ நீயே சொல்லு. You tell me in English. Dileepa approached, I mean not approached, like Indra, so it is like he went to Devaloka. So in those times it was possible that people were, they had the ability to go Anaka Rathavartmana. So that is what, so they used to go visit even Devas and come back. So he paid a visit to Indra. So he, after approaching Indra, Urvim prati asyatah. So he is returning back to Prithvi. Indra is in Devaloka, Swarga, right? So he went to Swarga to once pay a visit to Indra, and he is coming back. Urvim prati asyatah. In his marga, or in his way, Kalpataru and Surabhi. No. Under the shade of Kalpataru, Surabhi or Kamadhenu was there. Okay? Pura. Avyayam. Shakram. Akaranta Pumlinga Shakra Shabdasya Dvitiya Vibhakti Ekvachanantam Rupam Upasthaya. Levantam avyayam. Tava Dakaranta Trishlingeshu Yushmat Shabdasya Shashti Vibhakti Ekvachanantam Rupam Urvim Ikaranta Strilinga Urvi Shabdasya Dvitiya Vibhakti Ekvachanantam Rupam Prati Avyayapadam Yasyataha. Akaranta Pumli. Visheshanam to what? You are forgetting the fundamental rule. Yasyataha Dileepa. Hey. What is the Anvaya that you told here? Urvim prati yasyataha tava. Pathi. Oi. Urvim prati yasyataha tava pathi. Tava pathi. Tava ityasya visheshanam yasyataha. Where are you? Your mind is not here. You are somewhere else. Anyatra manaha adya tejasvi. Nashrausham. Yasyataha. It is Shashti. Shashti Takaranta Pumlinga Yasyat Shabdasya Shashti Vibhakti Ekvachanantam Rupam Asit Asau Bhuvidhatoho Lang Lakare Prathama Purusha Ekvachanantam Rupam
कल्पतरुच्छायाम् आकारान्त स्त्रीलिंग कल्पतरुच्छाया शब्दस्य द्वितीया विभक्ति एकवचनान्तं रूपम् आश्रिता आकारान्त स्त्रीलिंग आश्रिता शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं सुरभिः ईकारान्त स्त्रीलिंग सुरभि शब्दस्य प्रथमा विभक्ति एकवचनान्तं रूपं पथि सप्तमी विभक्ति सप्तमी किमन्तः नकारान्तः नकारान्त पथिन् पथिन् पन्थाः पन्थानौ पन्थानः पन्थानं पन्थानौ पथः पथा नकारान्त पुंलिंग पथिन् शब्दस्य सप्तमी विभक्ति एकवचनान्तं रूपम् कल्पतरुच्छायां कल्पतरोः छाया कल्पतरुच्छाया तां कल्पतरुच्छायाम् षष्ठी तत्पुरुष once recite the shloka पुरा शक्रमुपस्थाय तवोर्वीं प्रतियास्यतः आसीत् कल्पतरुच्छायामाश्रिता सुरभिः पथि तर्हि अद्य अत्रैव स्थापयामः।